ओम श्री गणेशाय नमः। अथ श्री हनुमत स्वरमाला स्तोत्र। अंजनागर्भ संभूत अग्निमित्रस्य पुत्रक नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये आदित्य सदृशं बालम् अरुणोदय संभवम् नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये इंगितस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये ईश्वरस्यांश संभूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये उदतिक्रमणं वीरम् उदारचरितं विभो नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये ऊर्वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये वृक्षाखाद्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये ह्रील् इत्यादि वर्णानाम् उच्चारण विधायकं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये एधमान शरीरं तं राजमान मुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये औषधादि समानीतं दिव्यौषधसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभो नमामि रामदूतं तं सर्वकार्यार्थ सिद्धये श्री हनुमदष्टकं विलोभनीय शेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनाम जापकं नमामि रामसेवकम् विखंडितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुगारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयोखधारकं विरोधिवर्गधारकं कृपाकटाक्षगोचरं नमामि भक्तनागरं श्रीमारुतिस्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीव सचिवाय ते जन्म मृत्यो भयघनाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशयायस्तु नमो मर्कटरूपिणे यक्षराक्षस शार्दूल
सर्पवृश्चिकभिहृते महाबलाय वीराय चिरंजीविन उद्धृते हारिणे वज्रदेहाय चोल्लंघित महाब्दये बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशय नाशय स्वास्त्रितानाम भयदं य एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजये भवेत् अंजनागर्भसम्भूतं अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊर्वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये वृक्षाखाद्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ह्रील् इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमान शरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधादिसमानीतं दिव्यौषधसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमदष्टकं विलोभनीयशेखरं महाप्रतापिवानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकं विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुगारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयोखधारकं विरोधिवर्गधारकं कृपाकटाक्षगोचरं नमामि भक्तनागरं श्रीमारुतिस्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च
वनौकसां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञान सुधा सिंधु निमग्नाय महीयसे आंजनेयाय शूराय सुग्रीव सचिवायते जन्म मृत्यो भयघनाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशयायस्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभिहृते महाबलाय वीराय चिरंजीविन उद्धृते हारिणे वज्रदेहाय चोल्लंघित महाब्दये बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशय नाशय स्वास्त्रितानां भयदं य एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजये भवेत् अंजनागर्भसम्भूतं अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊर्वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये वृक्षाखाद्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ह्रील् इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमान शरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधादिसमानीतं दिव्यौषधसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमदष्टकं विलोभनीयशेखरं महाप्रतापिवानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकं विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुगारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयोखधारकं विरोधिवरगदारकं कृपाकटाक्षगोचरं
नमामि भक्तनागरं। श्रीमारुतिस्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते। नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने। भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने। गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च। वनौकसां वरिष्ठाय वशिने वनवासिने। तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे। आञ्जनेयाय शूराय सुग्रीव सचिवाय ते। जन्म मृत्यो भयघ्नाय सर्वक्लेशहराय च। नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे। यातनानाशयायस्तु नमो मर्कटरूपिणे। यक्षराक्षसशार्दूल सर्पवृश्चिकभिहृते। महाबलाय वीराय चिरञ्जीविन उद्धृते। हारिणे वज्रदेहाय चोल्लङ्घित महाब्दये। बलिनामग्रगण्याय नमो नः पाहि मारुते। लाभदोषे त्वमेवाशु हनुमन् राक्षसान्तक। यशो जयं च मे देहि शत्रुन्नाशय नाशय। स्वाश्रितानां भयदं य एवं स्तौति मारुतिं। हानिः कुतो भवेत् तस्य सर्वत्र विजये भवेत्। अंजनागर्भसम्भूतं अग्निमित्रस्य पुत्रकं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवम्। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इंगितस्य रामस्य दूतकार्यपरायणं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरस्यांशसम्भूतं ईषणारहितं हरिं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदतिक्रमणं वीरम् उदारचरितं विभो। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऊर्वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। वृक्षाखाद्यायिनं शान्तं मृग्यमाणपदार्चितं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ह्रील् इत्यादिवर्णानाम् उच्चारणविधायकं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमान शरीरं तं राजमानमुखाकृतिं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औषधादिसमानीतं दिव्यौषधसमन्वितं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभो। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। श्रीहनुमदष्टकं। विलोभनीयशेखरं महाप्रतापि वानरं। त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं। जगज्जनार्चितार्चितं जगज्जनानुमोदितं। पुरारिनाम जापकं नमामि रामसेवकं। विखण्डितं त्रिपातकं समीरणात्मजातकं। विभीषणादिमण्डितं नमामि राममण्डितं। कपीशयोगकारकं नखायुगारिघातकं। निशाचरादिमारकं नमामि सामगायकं। यशोवितानधारिणं प्रचण्डरौद्रलोचनं। समस्तकष्टमोचनं नमामि वायुनन्दनं।
पिशङ्गपुच्छसुन्दरं गदास्त्रधारि वानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयोखधारकं विरोधिवरगदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरं। श्रीमारुतिस्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीव सचिवाय ते जन्म मृत्यो भयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशयायस्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोल्लङ्घित महाब्दये बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशय नाशय स्वाश्रितानां भयदं य एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजयी भवेत्। अंजनागर्भसम्भूतं अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊर्वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये वृक्षाखाद्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृ इत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधादिसमानीतं दिव्यौषधसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमदष्टकं विलोभनीयशेखरं महाप्रतापिवानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनाम जापकं नमामि रामसेवकं
विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुगारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयोखधारकं विरोधिवर्गधारकं कृपाकटाक्षगोचरं नमामि भक्तनागरं श्रीमारुतिस्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीव सचिवाय ते जन्म मृत्यो भयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशयायस्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोल्लङ्घित महाब्दये बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशय नाशय स्वास्त्रितानां भयदं य एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजये भवेत् अञ्जनागर्भसम्भूतं अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊर्वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये वृक्षाखाद्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रील्रि इत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधादिसमानीतं दिव्यौषधसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं
नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमदष्टकम् विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकं विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुगारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयोखधारकं विरोधिवरगदारकं कृपाकटाक्षगोचरं नमामि भक्तनागरं श्रीमारुतिस्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीव सचिवाय ते जन्ममृत्युभयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूतपिशाच भयहारिणे यातनानाशयायस्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोल्लङ्घित महाब्दये बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशय नाशय स्वास्त्रितानां भयदं य एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजये भवेत् अञ्जनागर्भसम्भूतं अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊर्वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये वृक्षाखाद्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्तिज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ह्रील् इत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं
नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधादिसमानीतं दिव्यौषधसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमदष्टकं विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनाम जापकं नमामि रामसेवकं विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुगारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयोखधारकं विरोधिवर्गधारकं कृपाकटाक्षगोचरं नमामि भक्तनागरं श्रीमारुतिस्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीव सचिवाय ते जन्म मृत्यो भयघनाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशयायस्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोल्लङ्घित महाब्दये बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशय नाशय स्वास्त्रितानां भयदं य एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजये भवेत् अञ्जनागर्भसम्भूतं अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊर्वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये वृक्षाखाद्यायिनं शान्तं मृग्यमाणपदार्चितं
नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ह्रील् इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमान शरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधादिसमानीतं दिव्यौषधसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमदष्टकं विलोभनीयशेखरं महाप्रतापि वानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकं विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुगारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयोखधारकं विरोधिवर्गधारकं कृपाकटाक्षगोचरं नमामि भक्तनागरं श्रीमारुतिस्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीव सचिवाय ते जन्म मृत्यो भयघ्नाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशयायस्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोल्लङ्घित महाब्दये बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशय नाशय स्वाश्रितानां भयदं य एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजये भवेत् अञ्जनागर्भसम्भूतं अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इङ्गितस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतं ईषणारहितं हरिं
नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदतिक्रमणं वीरम् उदारचरितं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊर्वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये वृक्षाखाद्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ह्रील् इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमान शरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधादिसमानीतं दिव्यौषधसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमदष्टकं विलोभनीयशेखरं महाप्रतापिवानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकं विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुगारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयोखधारकं विरोधिवर्गधारकं कृपाकटाक्षगोचरं नमामि भक्तनागरं श्रीमारुतिस्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीव सचिवाय ते जन्म मृत्यो भयघनाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशयायस्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोल्लङ्घित महाब्दये बलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशय नाशय स्वास्त्रितानां भयदं य एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजये भवेत् अञ्जनागर्भसम्भूतं अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं
सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरस्यांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदतिक्रमणं वीरम् उदारचरितं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऊर्वेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये वृक्षाखाद्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ह्रील् इत्यादि वर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमान शरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधादिसमानीतं दिव्यौषधसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभो नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमदष्टकं विलोभनीयशेखरं महाप्रतापिवानरं त्रिलोकभक्तरञ्जनं भजे समीरनन्दनं जगज्जनार्चितार्चितं जगज्जनानुमोदितं पुरारिनामजापकं नमामि रामसेवकम् विखण्डितं त्रिपातकं समीरणात्मजातकं विभीषणादिमण्डितं नमामि राममण्डितं कपीशयोगकारकं नखायुगारिघातकं निशाचरादिमारकं नमामि सामगायकं यशोवितानधारिणं प्रचण्डरौद्रलोचनं समस्तकष्टमोचनं नमामि वायुनन्दनं पिशङ्गपुच्छसुन्दरं गदास्त्रधारिवानरं जितेन्द्रियादिवन्दितं नमामि रामपालितं महासमुद्रलङ्घितं महोरगादिनाशितं प्रपञ्चभारहारकं नमामि विघ्नघातकं सुधामयोखधारकं विरोधिवर्गधारकं कृपाकटाक्षगोचरं नमामि भक्तनागरं श्रीमारुतिस्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिर्निर्जितवाताय लक्ष्मणप्राणदाय च वनौकसां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधा सिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीव सचिवाय ते जन्म मृत्यो भयघनाय सर्वक्लेशहराय च नेदिष्ठाय प्रेतभूत पिशाच भयहारिणे यातनानाशयायस्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्पवृश्चिकभिहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारिणे वज्रदेहाय चोल्लङ्घित महाब्दये बलिनामग्रगण्याय नमो नः पाहि मारुते
लाभदोषे त्वमेवाशु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रुन्नाशय नाशय स्वाश्रितानां भयदं य एवं स्तौति मारुतिं हानिः कुतो भवेत् तस्य सर्वत्र विजये भवेत्।